श्रीगुरुस्तोत्र अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुर्वे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरुवे नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः स्थावरं जंगमं व्याप्तं यत्किञ्चित् सचराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः चिन्मयं व्यापि यत्सर्वम् त्रैलोक्यं सचराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुर्वे नमः सर्वश्रुतीशिरो विराजितपदाम्बुजः वेदान्ताम्बुजसूयोस्त तस्मै श्रीगुरुवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनम् नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढः तत्त्वमाला विभूषितः मुक्तिप्रदाता च तस्मै श्रीगुरवे नमः कर्मबन्धविदाहिने आत्मज्ञानप्रदायेन तस्मै श्री गुरुवे नमः शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरुवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानम् तस्मै श्रीगुरुवे नमः मन्नाथः श्रीजगन्नाथः मद्गुरु श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः गुरुरादिरनादिश्च गुरुः परमदैवतं गुरो परतरं नास्ति अस्मै श्रीगुरुवे नमः यः सप्तेन जगत् सर्वं यत्प्रकाशिन भ्रान्ति यत् यदानन्देन नन्दयन्ति अस्मै श्रीगुरुवे नमः नित्यशुद्धं निराभासम् निराकारं निरञ्जनम् नित्यबोधं चिदानन्दं गुरुर्ब्रह्मा नमाम्यहम् ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदम् मन्त्रमूलं गुरोर्वाक्यम् मोक्षमूलं गुरोर्कृपा नमामि श्रीगुरुपादपल्लवम् स्मरामि श्रीगुरुनामनिर्मलम् पश्यामि श्रीगुरुरूपसुन्दरम् शृणोमि श्रीगुरुकीर्ति अद्भुतम् श्रीगुरुवे नमः तस्मै श्रीगुरुवे नमः तस्मै श्रीगुरुवे नमः